sum thầm pam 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 ham ham sum sum thum thum pam pam cham cham chim chim shrim shrim राम राम ह्रीं ह्रीं द्रवे द्रवे नमो हृदय भगवते श्रीमते ॐ ह्रीं क्रों मम पापं खण्डे खण्डे जय जय दह दह पच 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 ॐ नमो अरं झं झुं श्रीं हं सं झं वं रः य स क्षां क्षीं क्षुं क्षं क्षं क्षुं क्षौं क्षं श श्रीं ह्रां ह्रीं ह्रूं ह्रं ह्रं ह्रूं ह्रौं ह्रं ह्रा रां ह्रीं द्रवे द्रवे नमो हृदय भगवते श्रीमते ठ ठ अस्माकं श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शान्तिरस्तु कान्तिरस्तु कल्याणमस्तु स्वाहा। एवं अस्माकं कार्यसिद्ध्यर्थं सर्वविघ्ननिवारणार्थं श्रीमद्भगवत् अनंत सर्वज्ञ परमेष्टि परम पवित्राय नमो नमः। अस्माकं श्री शांति भट्टारक पाद पद्म प्रसाद सद्धर्म शिवलायुरारोगेश्वर्य अभिवृद्धिरस्तु सद्धर्म सशिष्य परिशिष्य वर्गा प्रसिद्धन्तु नः। ॐ रश्वादय शिवतमान् चतुर्विंशति अर्हन्तु भगवन्तः सर्वज्ञः परमङ्गलं देह अस्माकं इहामुत्र च सिद्धिं तन्वन्तु सद्धर्म कार्येषु इहामुत्र च सिद्धिं प्रच्छन्तु नः। ॐ नमो हृदय भगवते श्रीमते श्रीमत्पार्श्वतीर्थङ्कराय श्रीमत्त्रय रूपाय दिव्यतेजमूर्तये प्रभामण्डलमण्डिताय द्वादशगण सहिताय अनंतचतुष्टय सहिताय समर्षण केवल ज्ञान लक्ष्मी शोभिताय अष्टादशतुष्टयताय शतवाणी संयुक्ताय परमेष्टि पवित्राय सम्यज्ञानाय स्वयंभुवे सिद्धाय बुद्धाय परमात्मने सुख त्रैलोक्यमहिताय संसार अनंत संसार चक्र परिमर्दनाय अनंत ज्ञान दर्शन वीर सुखासत्पदाय त्रैलोक्य विशंकराय सत्यज्ञानाय सत्यब्रह्मणे बृहत्फणामण्डल मंडिताय ऋषियारिका श्रावक श्राविका प्रभुचतुसंकोप सर्वनाशनाय ख्यातिकरं शंकराय अचराय अपवाय अस्माकं श्रेष्ठ श्रीमन रविकांत जैन जी बंडा निवासिना सपरिवार एवं श्रेष्ठ श्रीमन वीरेंद्र जैन जी सागर निवासिना सुनपुरा निवासिना सपरिवार एवं श्रेष्ठ श्रीमन गौरव जैन जी रजनी मेरू जैन जी सुनपुरा निवासिना सपरिवार एवं श्रेष्ठ श्रीमान अभिषेक जैन जी मवई अक्षय जैन जी संकल्प जी मंजू जी सविता जी ममता जैन जी सुनीता जी शशि जी एवं ज्ञान दानम गुरुकुल के समस्त छात्र छात्राएं एवं श्रेष्ठ श्रीमान अशोक कुमार जैन जी एडवोकेट श्रीमती मीना जी आगरा निवासी सपरिवार एवं श्रेष्ठ श्रीमान प्रबल कुमार जैन जी श्रीमती उषा जी राजन जी इंदौर निवासी सपरिवार एवं संस्थानम अभय दानम सपरिवारस्य व्याधिं घिनन्तु व्याधिं घिनन्तु व्याधिं घिनन्तु। श्री अभिषेक पूजन प्रसाद अस्माकं सेवकानां सर्वदोषोक्षोपय पीडा विनाशनं भवतु। ॐ नमो हृदय भगवते प्रचनशे दुष्कर्मशय दिव्यते च मूर्तये नमः। श्री शांतिनाथाय शांतिकराय सर्वविघ्नप्रणाशनाय सर्वरोगोत्पत्तिविनाशनाय सर्वपर्कचरोपद्रवविनाशनाय सर्वशान्तिकराय ॐ राम ह्रीं ह्रूं रं रमस्य मम सर्वविघ्नं शान्तिं कुरु कुरु मम सर्वतुष्टिं कुरु कुरु मम सर्वपुष्टिं कुरु कुरु स्वाहा। मम कामं हरिकामं बलिकामं क्रोधं पापं वरं च अग्निवायुभयं सर्वशत्रुविघ्नं सर्वोपसर्गं सर्वविघ्नं सर्वराज्यभयं सर्वचोरदोषभयं सर्वसर्वशिष्यादिभयं सर्वग्रहभयं सर्वदोषं व्याधिं डावरं च सर्वपरमन्त्रं सर्वात्मघातं परघातं च सर्वशूलरोगं कक्षिरोगं अक्षिरोगं शरीरोगं जलरोगं च सर्वनर्मारिं सर्वपचाश्मैशाचमारिं सर्वससिद्धां वृक्षककुलपुत्रपशुफलमारिं सर्वराष्ट्रमारिं सर्वदेवताशाकिलाकिनीं भयानीं सर्ववेदनीयं सर्वमोहनीयं सर्वाप्स्मारिं अस्माकं शुकरं जनितं खानि दुष्टजनकृतान् मन्दतदुष्टदोषान् सर्वदोषदेवानवीनासयोगिनीकृतोषान् सर्वाष्टकीनां जनितविष्मयानि सर्वसार्वजन्मवृक्षिक सर्वाधिकृतोषान् सर्वस्यास्पदाधिकृतोषान् परशत्रुकृतमानचटं विद्वेषं मोहनवशीकरणाधिकृतोषान् ॐ ह्रीं अस्वयं चक्रविक्रम सतते च बलशौर्यवीरशान्ति पुरे पुरे सर्वजीवानन्दनं सर्वजनानन्दनं सर्वभव्यानन्दनं सर्वगोकुलानन्दनं च सर्वग्राम नगर खेत कर्वट पट्टं पट्टं तन्मुख सम्भानन्दनं सर्वानन्दनं कुरु कुरु स्वाहा। यत्सुखं त्रिषु लोकेषु व्याधिवसन्वर्जितम् अभयं श्रेयम् आरोग्यं सुस्थिरस्तु विधीयते शान्तिरस्तु शिवमस्तु जयोस्तु नित्यमारोग्यमस्तु अस्माकं तुष्टिरस्तु पुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु दीर्घायुरस्तु दीर्घायुमानि सदा सन्तु सद्धर्म शुभलायुरारोग्यैश्वर्य अभिवृद्धिरस्तु। ॐ ह्रीं श्रीं क्लीं ऐं ॐ ह्रीं श्रीं क्लीं ऐं नमः सर्वशान्तिं कुरु स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं नमः सर्वशान्तिं कुरु कुरु स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं नमः सर्वशान्तिं कुरु कुरु स्वाहा। अयं सकसपिलतित्वात्मनल्पं धीरं वीरं शरीरं निरुपं चिकीर्तिं सिद्धिं वृद्धिं समृद्धिं ततः सुदुच्चेपतापं कान्तिं शान्तिं समाधिं चिकित्तमा शान्तिधारा शान्तिधारा शान्तिधारा। जगानां प्रतिपालकानां यतीन्द्र सामान्यतपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञा करोतु शान्तिं भगवान् जिनेन्द्र, करोतु शान्तिं भगवान् जिनेन्द्र, करोतु शान्तिं भगवान् जिनेन्द्र। जय बोलो।